नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं रघुवंशमहाकाव्यस्य पंचम सर्गस्य प्रश्नोत्तरस्य दशम भागस्य विषये आलोचनां कुर्मः। तर्हि अयान्तु विषयारम्भं करिष्यामः। प्रतिषेधरोक्ष्यम् इत्यत्र रोक्ष्यपदस्यार्थः कः? पारुष्यम्। अरिशब्दस्यार्थः कः? शत्रुः। प्रियं वदः अजं कं मंत्रम् अददात्? गांधर्वमंत्रम्। सोमोद्भवा का? नर्मदा। नर्मदायाः नामान्तरं किं? सोमोद्भवा। पयः शब्दस्यार्थः कः? जलम्। पवित्रम् इत्यस्य पर्यायवाचिनः शब्दाः के भवन्ति? पूतं, पावनं, स्वच्छं, शुद्धं। नृषोमाः अत्र विग्रहवाक्य समासं च लिखत। नृषु सोमाः नृषोमाः। सप्तमी तत्पुरुष समासः। नृषोमा अत्र सोम शब्दस्यार्थः कः? चन्द्रः। अजः कस्मात् अस्त्रम् अग्रहीत्? प्रियं वदात्। सोमोद्भवा नदी कस्मात् उत्पन्ना? चन्द्रात्। किमर्थं नर्मदा नद्याः नाम सोमोद्भवा भवति? चन्द्रमातः उत्पन्ना इति कारणात् नर्मदायाः नाम सोमोद्भवा भवति। नृषोमाः कः? अजः। अजः सम्मोहनास्त्रं नीत्वा कुत्र पवित्रं कारितवान्? नर्मदा नद्याः जले। उदङ्मुखः इत्यस्यार्थः कः? उत्तरमुखः अथवा जलाभिमुखः। उपस्पृश्य इत्यस्यार्थः कः? आचम्य अथवा आचमनं कृत्वा पीत्वा वा। तथेत्युपस्पृश्य पयः पवित्रम् अत्र तथा शब्दस्यार्थः कः? तत्परं नाम प्रियं वदात् अस्त्रग्रहणात् परम्। दैवयोगात् आसेदुषो अत्र आसेदुषोः इत्यस्यार्थः कः? प्राप्तवतोः। आसादितवतोः मीलितयोः इत्यर्थः। प्रियं वदः कुत्र अगच्छत्? चैत्ररथस्योद्यानं प्रति। चैत्ररथः कः? कुबेराः। चैत्ररथस्योद्यानं प्रति कः गतवान्? प्रियं वदः। अजः कुत्र अगच्छत्? विदर्भदेशान्। द्वौ अचिन्त्य हेतुकौ कुत्र मीलितवन्तौ? मार्गे। प्रियं वदः किमर्थं चैत्ररथस्योद्यानम् अगच्छत्? कुबेरस्योद्याने अयं प्रियं वदः पूर्वे उद्यानरक्षकः आसीत् इति कारणात् तत्र कुबेरोद्यान संरक्षणार्थम् अगच्छत्। अयं प्रियं वदः। अजः किमर्थं विदर्भदेशान्
गतवान् सुराज्य शासन कारणात् तथा स्वयंवरार्थं च विदर्भ देशान् अजः गतवान्। एको ययौ चैत्रथ प्रदेशान् इत्यत्र एकपदेन कस्य ग्रहणं प्रियं वदस्य। सौराज्यरस्यानपरो विदर्भान् अत्र अपरपदेन कस्य ग्रहणं अजस्य। विदर्भान् इत्यत्र किमर्थं बहुवचनं। देशवाचक शब्दाः बहुवचनान्ताः भवन्ति। तस्मात् विदर्भान् इत्यत्र बहुवचनम् अकरोत्। एकापरयोः प्रियं वदः एकः अथवा अपरः। एकः एकापरयोः अजः एकः अथवा अपरः अपरः। क्रथकैशिकेन्द्रः कः भोजः। क्रथकैशिकेन्द्रः कुत्र तस्थिवान् आसीत्। नगरोपकण्ठे। अजस्य कृते नगरोपकण्ठे कः दण्डायमानः आसीत्। भोजः अथवा क्रथकैशिकेन्द्रः पूर्णचन्द्रोदये कः प्रसन्नः भवति। चन्द्रः तथा समुद्रः अपि। समुद्रः प्रसन्नः सन् कुत्र आयाति। बेलां प्रति तटं प्रति। समुद्रसदृशः कः प्रसन्नमना आसीत्। भोजः चन्द्रोदये यथा समुद्रः प्रसीदति तथा कस्योदये भोजः प्रसीदति स्म। अजस्योदये प्रवृद्धोर्मि रिवोर्मिमाली अत्र सामान्य धर्मः कः प्रसन्नता अथवा आनन्दः। क्रथकैशिकेन्द्रश्चन्द्रम् अत्र चन्द्रः कः अजः। प्रत्युज्जगाम अयं प्रयोगः कस्मिन् लकारे अस्ति। लिट् लकारे। प्रवेश्य चैनं पुरमग्रयायी अत्र अग्रयायी कः भोजः। जनाः भोज विषये किं चिन्तितवन्तः। अतिथि इति चिन्तितवन्तः। जनाः अज विषये किं चिन्तितवन्तः। गृहस्वामी अथवा गृहप्रभुः इति चिन्तितवन्तः। जनाः भोजाजयोः विषये किं चिन्तितवन्तः। भोजः अतिथि राजकुमार अजः गृहस्वामी भवति इति। वैदर्भमागन्तुकमजं गृहेशम् अत्र वैदर्भः गृहेशयोः पदेन कयोः ग्रहणं करणीयं। भोजः अजयोः। विदर्भदेशः इदानीं कस्मिन् राज्ये अस्ति। मयराष्ट्रे इत्युक्ते महाराष्ट्रे। रघुवंशानुसारं नर्मदा नदी कस्मिन् देशे प्रवहति। मयराष्ट्रे। अद्य एतावत् पर्यन्तं दशमभागस्य विषये वयम् आलोचनां कृतवन्तः। श्वः एकादशभागस्य विषये आलोचनां करिष्यामः। अतः सर्वेभ्यः धन्यवादाः। नमो नमः।